Keep your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Om. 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 ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः न शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः. Just give me a moment. वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणी विनायकौ भवानी शङ्करौ वन्दे श्रद्धा विश्वासरूपिणौ याभ्यां विना न पश्यन्ति सिद्धा स्वान्तस्थमीश्वरम् वन्दे बोधमयं नित्यम् गुरुं शङ्कररूपिणं यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते नीलाम्बुजश्यामलकोमलाङ्गं सीता समारोपितवामभागम् पाणौ महासायकचारुचापं नमामि रामं प्रभुवं शनाथम् नमामि रामं रघुवंशनाथम् लाल देह लालीलसे अरुधरि लाल लकूर वज्रदेह दानवदलन जय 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 कपिसूर यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनं च प्रणमामि पुनः पुनः नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत् ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायण महामाला रत्नं वन्दे नीलात्मजम्
शान्तं शाश्वतमप्रमेयम् अनघम् निर्वाणशान्तिप्रदम् ब्रह्मा शम्भुफणीन्द्रसेव्यमनिशम् वेदान्तवेद्यं विभुम् रामाख्यं जगदीश्वरं सुरगुरुं मायामनुष्यं हरिं वन्देऽहं करुणाकरं रघुवरं भूपालचूडामणिं नान्या स्पृहा रघुपते हृदये स्मदीहे सत्यं वदामि च भवानखिलान्तरात्मा भक्तिं प्रयच्छ रघुपुङ्गवनिर्भरात्मे कामादिदोषरहितं कुरु मानसं च अतुलितबलधामं हेमशैलाभदेहं धनुजवनकृशानं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि वातजातं नमामि. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Sundarkandan session. We have completed first 9 sargas and we have started 10th sarga last week and we have seen first 20 mantras. So we'll continue from 21st mantra tonight. 10th sarga, 21st mantra. Lataji, we'll start with you. ददर्श सकपिस्तस्य बाहूशयनसंस्थितौ कपिस्तस्य बाहूशयनसंस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव ददर्श सकपिस्तस्य बाहूशयनसंस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव ददर्श सकपिस्तस्य बाहूशयनसंस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव ताभ्यां सपरिपूर्णाभ्यामुभाभ्यां राक्षसेश्वरः ताभ्यां सपरिपूर्णाभ्यामुभाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काशशृङ्गाभ्यामिव मन्दरः शुभे चलसङ्काशशृङ्गाभ्यामिव मन्दरः ताभ्यां सपरिपूर्णाभ्यामुभाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काशशृङ्गाभ्यामिव मन्दरः ताभ्यां सपरिपूर्णाभ्यामुभाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काशशृङ्गाभ्यामिव मन्दरः चूतपुन्नागसुरभिर्बकुलोत्तमसंयुतः च्यूतपुन्नागसुरभिर्बकुलोत्तमसंयुतः मृष्टान्नरससंयुक्तः पानगन्धपुरःसरः मृष्टान्नरससंयुक्तः पानगन्धपुरःसरः च्यूतपुन्नागसुरभिर्बकुलोत्तमसंयुतः मृष्टान्नरससंयुक्तः पानगन्धपुरःसरः च्यूतपुन्नागसुरभिर्बकुलोत्तमसंयुतः मृष्टान्नरससंयुक्तः पानगन्धपुरःसरः तस्य राक्षसराजस्य निश्चक्राममहामुखात् तस्य राक्षसराजस्य निश्चक्राममहामुखात् शयानस्य विनिश्वासः पूरयन्निव तद्गृहम् शयानस्य विनिश्वासः पूरयन्निव तद्गृहम् तस्य राक्षसराजस्य निश्चक्राममहामुखात् शयानस्य विनिश्वासः पूरयन्निव तद्गृहम् तस्य राक्षसराजस्य निश्चक्राममहामुखात् शयानस्य विनिश्वासः पूरयन्निव तद्गृहम् मुक्तामणिविचित्रेण काञ्चनेन विराजिता
मुक्तामणिविचित्रेण काञ्चनेन विराजिता मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननम् मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननम् मुक्तामणिविचित्रेण काञ्चनेन विराजिता मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननम् मुक्तामणिविचित्रेण काञ्चनेन विराजिता मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननम् रक्तचन्दनदिग्धेन तथा हारेण शोभिना रक्तचन्दनदिग्धेन तथा हारेण शोभिना पीनायतविशालेन वक्षसाभिविराजिता पीनायतविशालेन वक्षसाभिविराजिता रक्तचन्दनदिग्धेन तथा हारेण शोभिना पीनायतविशालेन वक्षसाभिविराजिता रक्तचन्दनदिग्धेन यथा हारेण शोभिना पीनायतविशालेन वक्षसाभिविराजिता पाण्डुरेणापविद्धेन क्षौमेण क्षतते पाण्डुरेणापविद्धेन क्षौमेण क्षतजे क्षणम् पाण्डुरेणापविद्धेन क्षौमेण क्षतजेक्षणम् महार्हेण सुसंवीतं पीतेनोत्तरवाससा महारेण सुसंवीतं पीतेनोत्तरवाससा पाण्डुरेणापविद्धेन क्षौमेण क्षतजेक्षणम् महारेण ससंवीतं पीतेनोत्तरवाससा सुसंवितं not ससंवितं Sorry. महारेण सुसंवीतं पीतेनोत्तरवाससा पाण्डुरेणापविद्धेन क्षौमेण क्षतजेक्षणम् महार्हेण सुसंवीतं पीतेनोत्तरवाससा विद्धेन क्षौमेण न इजद्वित्वा क्षौमेण क्षतजेक्षण ण इजद्वित्वा शतजेक्षणम् practice that माशराशिप्रतीकाशन्निश्वसन्तं भुजङ्गवत् माशराशिप्रतीकाशन्निश्वसन्तं भुजङ्गवत् गाङ्गे महति तोयान्ते प्रसुप्तमिव कुञ्जरम् गाङ्गे महति तोयान्ते प्रसुप्तमिव कुञ्जरम् माशराशिप्रतीकाशन्निश्वसन्तं भुजङ्गवत् गाङ्गे महति तोयान्ते प्रसुप्तमिव कुञ्जरम् माशराशि see masha that shakara rashi that shakara both are different, it should be heard differently and that she will be vitva माशराशि प्रतीकाशन् निश्वसन्तं भुजङ्गवत् गाङ्गे महति तोयान्ते प्रसुप्तमिव कुञ्जरम् चतुर्भिः काञ्चनैर्दीपैर्दीप्यमानं चतुर्दिशम् चतुर्भिः काञ्चनैर्दीपैर्दीप्यमानं चतुर्दिशम् प्रकाशीकृत सर्वाङ्गं मेघं विद्युद्गणैरिव प्रकाशीकृत सर्वाङ्गं मेघं विद्युद्गणैरिव चतुर्भिः काञ्चनैर्दीपैर्दीप्यमानं चतुर्दिशम् प्रकाशीकृत सर्वाङ्गं मेघं विद्युद्गणैरिव चतुर्भिः काञ्चनैर्दीपैर्दीप्यमानं चतुर्दिशम् प्रकाशीकृत सर्वाङ्गं मेघं विद्युद्गणैरिव पादमूलगताश्चापि ददर्श सुमहात्मनः पादमूलगताश्चापि ददर्श सुमहात्मनः पत्नी सप्रिय भार्य पत्नी सप्रिय भार्यस्य तस्य रक्षपतेर्गृहे Varshaji, can you just repeat it again? Yeah. पत्नी दीर्घ पत्नी स
विसर्गा सकार स द्वित्वा पत्नी सप्रिय भार्यस्य तस्य रक्षः पतेर्गृहे भार्यस्य तस्य रक्षः पतेर्गृहे पत्नी सप्रिय भार्यस्य तस्य रक्षः पतेर्गृहे पत्नी सप्रिय भार्यस्तस्य रक्षः पतेर्गृहे पादमूल पादमूलगताश्चापि ददर्शसु महात्मनः पत्नी सप्रिय भार्यस्य तस्य रक्षः पतेर्गृहे वेरी गुड पादमूलगताश्चापि ददर्शसु महात्मनः पत्नी सप्रिय भार्यस्य तस्य रक्षः पतेर्गृहे शशिप्रकाशवदना वरकुण्डलभूषणाः शशिप्रकाशवदना वरकुण्डलभूषणाः अम्लानमाल्याभरणा ददर्श हरियूथपः अम्लानमाल्याभरणा ददर्श हरियूथपः शशिप्रकाशवदना वरकुण्डलभूषणाः अम्लानमाल्याभरणा ददर्श हरियूथपः थैंक यू लता जी शशिप्रकाशवदना वरकुण्डलभूषणाः अम्लानमाल्याभरणा ददर्श हरियूथपः ललितमा for next 11 verses नृत्यवादित्रकुशला राक्षसेन्द्रभुजाङ्कगाः नृत्यवादित्रकुशला राक्षसेन्द्रभुजाङ्कः भुजाङ्कगाः भुजाङ्कहाः नृत्यवादित्रकुशला राक्षसेन्द्रभुजाङ्कगाः भुजाङ्कगाः नृत्यवादित्रकुशला राक्षसेन्द्रभुजाङ्कगाः गाः full गाः is not there गाः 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 yeah say full again नृत्यवादित्रकुशला राक्षसेन्द्रभुजाङ्कगाः correct वराभरणधारिण्यो निषण्णाददृशे कपिः वरभरणधारिण्यो निषण्णातदृशे कपिः नृत्यवादित्रकुशला राक्षसेन्द्रभुजाङ्कगाः वरभरणधारिण्यो निषण्णातदृशे कपिः good नृत्यवादित्रकुशला राक्षसेन्द्रभुजाङ्कगाः वराभरणधारिण्यो निषण्णाददृशे कपिः वज्रवैदूर्यगर्भाणि श्रवणान्ते श्रूयोषिताम् वज्रवैदूर्यगर्भाणि श्रवणान्तेषु योषिताम् ददर्शतापनीयानि कुण्डलान्यङ्गदानि च तदर्शतापनीयानि कुण्डलान्यङ्गदानि च कुण्डलान्यङ्गदानि not यङ्गदानि कुण्डलान्यङ्गदानि तदर्शतापनीयानि कुण्डलान्यङ्गदानि च correct वज्रवैदूर्यगर्भाणि श्रवणान्तेषु योषिताम् तदर्शतापनीयानि कुण्डलान्यङ्गदानि च correct वज्रवैदूर्यगर्भाणि श्रवणान्तेषु योषिताम् ददर्शतापनीयानि कुण्डलान्यङ्गदानि च तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः विरकुण्डलैः completely you say no why are you eating it off तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः
विरराज विमानन्तन्नभस्तारागणैरिव विरराज विमानन्तन्नभ विरराज विमानन्तन्नभस्तारगणैरिव तासां चन्द्रोपमैर्वक्त्रैः शोभैर्ललितकुण्डलैः विरराज विमानन्तन्नभस्तारगणैरिव तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः विरराज विमानन्तन्नभस्तारागणैरिव मदव्यायामखिन्नास्ता राक्षसेन्द्रस्य योषितः मदव्यायामखिन्नास्ता राक्षसेन्द्रस्य योषितः तेषु तेष्ववकाशेषु प्रसुप्तास्तनुमध्यमाः तेष्ववकाशेषु प्रसुप्तास्तनुमध्यमाः मदव्यामखिन्नास्ता मदव्यायामखिन्नास्ता राक्षसेन्द्रस्य योषितः तेष्ववकाशेषु प्रसुप्तास्तनुमध्यमाः. So that shakara is a dicey thing. Teshu, teshva, vaka, she, and then shu. She, shu should come sound differently. Both are different shakaras. Madavyayamakhinnasta rakshasendrasya yoshitah. Teshu teshvavakasheshu prasuptastanu madhyamaha. Shup prasupta. There is a shu also, dvitva over there. अंगहारैस्तथैवान्या कोमलैर्नृत्यशालिनी अंगहारैस्तथैवान्या कोमलैर्नृत्यशालिनी नृत्यशालिनी अंगहारैस्तथैवान्या कोमलैर्नृत्यशालिनी विन्यस्तशुभ सर्वांगी प्रसुप्तावरवर्णिनी विन्यस्तशुभ सर्वांगी प्रसुप्तावरवर्णनी वर्णिनी वरवर्णिनी अहङ्कारैस्तथैवान्ये कोमलैर्नृत्यशालिनी तथैवान्या अहङ्कारैस्तथैवान्या कोमलैर्नृत्यशालिनी विन्यस्तशुभ सर्वांगी प्रसुप्तावरवर्णिनी. गुड अंगहारैस्तथैवान्या कोमलैर्नृत्यशालिनी विन्यस्तशुभ सर्वांगी प्रसुप्तावरवर्णिनी काचिद्वीणां परिष्वज्य प्रसुप्ता सम्प्रकाशते काचित् वीणां परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेव नलिनी पोतमाश्रिता महानदी प्रकीर्णेव नलिनी पोतमाश्रिता काचित् वीणां परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी महानदी प्रकीर्णेव नलिनी पोतमाश्रिता काचिद्वीणां परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेव नलिनी पोतमाश्रिता अन्या कक्षगतेनैव there is no anuswara that, right? Madduke nasite kshana. There is no dot anywhere, right? Let me just use my phone and enlarge. Mandu is there, or just give me a minute. Okay, Maddu.
अन्या कक्षगतेनैव मड्डुकेनासिते क्षणा अन्या कक्षगतेनैव मड्डुकेनासिते क्षणा प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला अन्या कक्षगतेनैव मड्डुकेनासिते क्षणा प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला अन्या कक्षगतेनैव मड्डुकेनासिते क्षणा प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला पटहं चारु सर्वाङ्गी न्यस्य शेते शुभस्तनी पटहञ्चारु सर्वाङ्गीनस्य शेते शुभस्तनी चिरस्य रमणं लब्ध्वा परिष्वज्येव कामिनी चिरस्य रमणं लब्ध्वा परिष्वज्येव कामिनी पटहञ्चारु सर्वाङ्गीन्यस्य शेते शुभस्तनी चिरस्य रमणं लब्ध्वा परिष्वज्येव कामिनी पटहं चारु सर्वाङ्गीन्यस्य शेते शुभस्तनी चिरस्य रमणं लब्ध्वा परिष्वज्येव कामिनी काचिद्वीणां परिष्वज्य सुप्ता कमललोचना काचिद्वीणां परिष्वज्य सुप्ता कमललोचना वरं प्रियतमं गृह्य सकामेव हि कामिनी वरं प्रियतमङ्गुगृह्य सकामेव हि कामिनी काचिद्वीणां परिष्वज्य सुप्ता कमललोचना वरं प्रियतमङ्गृह्य सकामेव हि कामिनी काचिद्वीणां परिष्वज्य सुप्ता कमललोचना वरं प्रियतमं गृह्य सकामेव हि कामिनी विपञ्चीं परिगृह्यान्या नियता नृत्यशालिनी विपञ्चीं परिगृह्यान्या नियता नृत्यशालिनी निद्रावशमनुप्राप्ता सह कान्तेव भामिनी निद्रावशमनुप्राप्ता सह कान्तेव भामिनी विपञ्चीं परिगृह्यान्या नियता नृत्यशालिनी निद्रावशमनुप्राप्ता सह कान्तेव भामिनी विपञ्चीं परिगृह्यान्या नियता नृत्यशालिनी निद्रावशमनुप्राप्ता सह कान्तेव भामिनी अन्या कनकसङ्काशैर्मृदुपीनैर्मनोरमैः अन्या कनकसङ्काशैर्मृदुपीनैर्मनोरमैः तङ्गं परिविध्याङ्गैः प्रसुप्ता मत्तलोचना मृदङ्गं परिविध्याङ्गैः प्रसुप्ता मत्तलोचना अन्या कनकसङ्काशैर्मृदुपीनैर्मनोरमैः मृदङ्गं परिविध्याङ्गैः प्रसुप्ता मत्तलोचना Thank you, Lalita ma'am. अन्या कनकसङ्काशैर्मृदुपीनैर्मनोरमैः मृदङ्गं परिविध्याङ्गैः प्रसुप्ता मत्तलोचना निखिला चे भुजपाशान्तरस्थेन कक्षगेन कृशोदरी भुजपाशान्तरस्थेन कक्षगेन कृशोदरी पणवेन सहानिन्द्या सुप्ता मदकृतश्रमा पणवेन सहानिन्द्या सुप्ता मदकृतश्रमा
भुजपाशान्तरस्थेन कक्षगेन कृशोदरी पणवेन सहा निन्द्या सुप्ता मदकृतश्रमा कृशोदरी दीर्घ भुजपाशान्तरस्थेन कक्षगेन कृशोदरी पणवेन सहा निन्द्या सुप्ता मदकृतश्रमा डिण्डिमं परिगृह्यान्या तथैवासक्तडिण्डिमा डिण्डिमं परिगृह्यान्या तथैवासक्तडिण्डिमा प्रसुप्ता तरुणं वत्समुपगुह्येव भामिनी प्रसुप्ता तरुणौ वत्समुपगुह्येव भामिनी डिण्डिमं परिगृह्यान्या तथैवासक्तडिण्डिमा प्रसुप्ता तरुणौ वत्समुपगुह्येव भामिनी डिण्डिमं परिगृह्यान्या तथैवासक्तडिण्डिमा प्रसुप्ता तरुणौ वत्समुपगुह्येव भामिनी काचिदाडम्बरं नारी भुजसम्भोगपीडितम् काचिदाडम्बरन्नारी भुजसम्भोगपीडितम् कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता काचिदाडम्बरन्नारी भुजसम्भोगपीडितम् कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता काचिदाडम्बरं नारी भुजसम्भोगपीडितम् कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कलशीमपविध्यान्या प्रसुप्ता भाति भामिनी कलशीमपविध्यान्या प्रसुप्ता भाति भामिनी वसन्ते पुष्पशबला मालेव परिमार्जिता वसन्ते पुष्पशबला मालेव परिमार्जिता कलशीमपविध्यान्या प्रसुप्ता भाति भामिनी वसन्ते पुष्पशबला मालेव परिमार्जिता कलशीमपविध्यान्या प्रसुप्ता भाति भामिनी वसन्ते पुष्पशबला मालेव परिमार्जिता पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमौ पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमौ उपगुह्याबला सुप्ता निद्रा बलपराजिता उपगुह्याबला सुप्ता निद्रा बलपराजिता पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमौ उपगुह्याबला सुप्ता निद्रा बलपराजिता पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमौ उपगुह्याबला सुप्ता निद्रा बलपराजिता अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्या पत्राक्षी पूर्णेन्दुसदृशानना अन्या मालिङ्ग्यसुश्रोणीं प्रसुप्ता मदविह्वला अन्या मालिङ्ग्य शुश्रोणी प्रसुप्ता मदविह्वला अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्या मालिङ्ग्य शुश्रोणीं प्रसुप्ता मदविह्वला अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्या मालिङ्ग्यसुश्रोणीं प्रसुप्ता मदविह्वला आतोद्यानि विचित्राणि परिष्वज्य आतोद्यानि विचित्राणि परिष्वज्य परस्त्रियः निपीड्य च कुचैः सुप्ताः कामिन्यः कामुकानिव निपीड्य च कुचैः सुप्तः कामिन्यः कामुकानिव
आतोद्यानि विचित्राणि परिष्वज्य वरस्त्रियः निपीड्या च कुचैः First सुप्तः you're saying nipidya, the nipidya. Okay, matra. Ati matra is spoken. निपीड्य च कुचैः सुप्तः कामिन्यः कामुकानिव आतोद्यानि विचित्राणि परिष्वज्य वरस्त्रियः निपीड्य च कुचैः सुप्तः कामिन्यः कामुकानिव तासामेकान्तविन्यस्ते शयानां शयने शुभे तासामेकान्तविन्यस्ते शयानौ शयने शुभे ददर्श रूपसम्पन्नामथ तां सकपि स्त्रियम् ददर्श रूपसम्पन्नामथ तांसकपि स्त्रियम् तासोमेकान्तविन्यस्ते शयानौ शयने शुभे ददर्श रूपसम्पन्नामथ तांसकपि स्त्रियम् तासामेकान्तविन्यस्ते शयानां शयने शुभे ददर्श रूपसम्पन्नामथ तां सकपि स्त्रियम् मुक्तामणिसमायुक्तैर्भूषणैः सुविभूषिता मुक्तामणिसमायुक्तैर्भूषणैः सुविभूषिताम् विभूषयन्तीमिव च स्वश्रिया भुवनोत्तमम् विभूषयन्तीमिव च स्वश्रिया भवनोत्तमम् मुक्तामणिसमायुक्तैर्भूषणैः सुविभूषिताम् विभूषयन्तीमिव च स्वश्रिया भुवनोत्तमम् मुक्तामणिसमायुक्तैर्भूषणैः सुविभूषिता विभूषयन्तीमिव च स्वश्रिया भवनोत्तमम् गौरीं कनकवर्णाभामिष्टामन्तःपुरेश्वरीम् गौरीं कनकवर्णाभामिष्टामन्तःपुरेश्वरीम् कपिर्मन्दोदरीं तत्र शयानां चारुरूपिणी कपिर्मन्दोदरीं तत्र शयानां चारुरूपिणीं गौरीं कनकवर्णाभामिष्टामन्तःपुरेश्वरीं कपिर्मन्दोदरीं तत्र शयानां चारुरूपिणीं गौरीं कनकवर्णाभामिष्टामन् गौरीं कनकवर्णाभामिष्टामन्तःपुरेश्वरीं कपिर्मन्दोदरीं तत्र शयानां चारुरूपिणीं सतां दृष्ट्वा महाबाहुर्भूषितां मारुतात्मजः तां दृष्ट्वा महाबाहुर्भूषितां मारुतात्मजः तर्कयामास सीतेति रूपयौवनसम्पदा तर्कयामास सीतेति रूपयौवनसम्पदा सतां हर्षेण महता युक्तो ननन्दहरियूथपः हर्षेण महता युक्तो ननन्दहरियूथपः सतां दृष्ट्वा महाबाहुर्भूषितां मारुतात्मजः तर्कयामास सीतेति रूपयौवनसम्पदा हर्षेण महता युक्तो ननन्दहरियूथपः सतां दृष्ट्वा महाबाहुर्भूषितां मारुतात्मजः तर्कयामास सीतेति रूपयौवनसम्पदा हर्षेण महता युक्तो ननन्दहरियूथपः आस्फोटयामास चुचुम्बपुच्छम् आस्फोटयामास चुचुम्बपुच्छम् ननन्दचिक्रीड जगौ जगाम ननन्दचिक्रीड जगौ जगाम
स्तम्भानरोहन् निपपात भूमौ स्तम्भानरोहन्निपपात भूमौ निदर्शयन् स्वां प्रकृतिं कपीनाम् निदर्शयन् स्वां प्रकृतिं कपीनाम् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे दशमः सर्गः हरि ओम् तत्सत् सुन्दरकाण्डे दशमः सर्गः हरि ओम् तत्सत् अस्फोटयामास चुचुम्बपुच्छं ननन्दचिक्रीडजगौ जगाम स्तम्भानरोहन्निपपात भूमौ निदर्शयन् स्वां प्रकृतिं कपीनाम् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे दशमः सर्गः हरि ओम् तत्सत् Thank you, Nikhilaji. Beautiful. आस्फोटयामास चुचुम्बपुच्छं ननन्दचिक्रीडजगौ जगाम स्तम्भानरोहन्निपपात भूमौ निदर्शयन् स्वां प्रकृतिं कवीनाम् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे दशमः सर्गः हरि ओम् तत्सत्. Sananita Krupa, we have completed this sarga. Let's dive into next immediately. Sharanya, let's start with you the new chapter. Ekadasha sargah. अवधूय च तां बुद्धिं बभूवावस्थितस्तदा अवधूय च तां बुद्धिं बभूवावस्थितस्तदा Very good. जगाम चापरां चिन्तां सीतां प्रति महाकपिः जगाम चापरञ्चित्तां सीतां प्रति महाकपिः चिन्तां जगाम चापरां चिन्तां चिन्तां और चिन्तां चिन्तां जगाम चापरां चिन्तां सीतां प्रति महाकपिः अवधूय च तां बुद्धिं बभूव अवस्थितः तदा स बभूवावस्थितस्तदा बभूवावस्थितस्तदा करेक्ट अवधूय च तां बुद्धिं बभूवावस्थितस्तदा जगाम चापरं चिन्तां सीतां प्रति महाकपिः अवधूय च तां बुद्धिं बभूवावस्थितस्तदा जगाम चापरां चिन्तां सीतां प्रति महाकपिः न रामेण वियुक्ता सा स्वप्तुमर्हति भामिनी न रामेण वियुक्ता सा स्वप्तुमर्हति भामिनी न भोक्तुं नाप्यलङ्कर्तुं न पानमुपसेवितुम् न भोक्तुं नाप्यलङ्कर्तुं न पानमुपसेवितुं न रामेण वियुक्ता सा स्वप्तुमर्हति भामिनी न भोक्तुं नाप्यलङ्कर्तुं न पानमुपसेवितुं भोक्तुं नापि अलङ्कर्तुं न पानम् upasevitum. Means what? The whole last chapter towards the end, whatever verses, there's a beautiful description of the lady whom he saw.
So every part of her body is described over there very beautifully. So when Hanumanji has gone into the chamber, so seeing Mandodari, he felt it was Sita. So now he's saying Ramena Viyuktasa, without Rama, Ramena Viyukta. Apart from Rama, Swapna Swaptum Arhati Bhamini. This beautiful lady would have not been able to sleep only. Swapna Swapnum Arhati. Then Na Bhoktum. She would have not been able to eat also. Na api alankartum. She would have not decorated with so much of abharanas on her. Na panam upasevitum. She would have not eaten, drunk also anything. So on this nicely well dressed, the beautiful description was over. Whatever last verses, there is a beautiful description. So seeing that, he wondered if it was Sita in that chamber. Oh, I'm so happy I found her. So, but he was happy that he found her, and then he realized that this definitely can't be Sita. Ramena viyukta sa na swaptum arhati, na bhoktum arhati, na alankartum ashaknoti, na panam upasevitam. That is how he is, that much his conviction is that how Sita would be. So that's what the verse is. न रामेण वियुक्ता सा स्वप्तुमर्हति भामिनी न भोक्तुं नाप्यलङ्कर्तुं न पानम् उपसेवितुं नान्यन्नरमुपस्थातुं सुराणामपि चेश्वरम् नान्यन्नरमुपस्थातुं सुराणामपि चेश्वरम्. Very good. न हि राम समः कश्चित् विद्यते त्रिदशेष्वपि न हि रामसमः कश्चित् विद्यते त्रिदशेष्वपि. Very good. नान्यन्नरमुपस्थातुं सुराणामपि चेश्वरम्. न हि रामसमः कश्चित् विद्यते त्रिदशेष्वपि. Very good. नान्यन्नरमुपस्थातुं सुराणामपि चेश्वरम् न हि रामसमः कश्चित् विद्यते त्रिदशेष्वपि अन्येयमिति निश्चित्य भूयस्तत्र चचारसः अन्येयमिति निश्चित्य भूयस्तत्र चचारसः. पानभूमौ हरिश्रेष्ठः सीता सन्दर्शनोत्सुकः पानभूमौ हरिश्रेष्ठः सीता सन्दर्शनोत्सुकः. अन्येयमिति निश्चित्य भूयस्तत्र चचारसः. पानभूमौ हरिश्रेष्ठः सीता सन्दर्शनोत्सुकः. अन्येयमिति निश्चित्य भूयस्तत्र चचारसः पानभूमौ हरिश्रेष्ठः सीता सन्दर्शनोत्सुकः क्रीडितेनापराः क्लान्ता गीतेन च तथा पराः क्रीडितेनापराः क्लान्ता गीतेन च तथा पराः. नृत्येन चापराः क्लान्ताः पानविप्रहतास्तथा नृत्येन चापराः क्लान्ताः पानविप्रहतास्तथा. क्रीडितेनापराः क्लान्ता गीतेन च तथा पराः. नृत्येन चापराः क्लान्ताः पानविप्रहतास्तथा. Very good. क्रीडितेनापराः क्लान्ता गीतेन च तथा पराः नृत्येन चापराः क्लान्ताः पानविप्रहतास्तथा मुरजेषु मृदङ्गेषु चेलिकासु च संस्थिताः मुरजेषु मृदङ्गेषु चेलिकासु च संस्थिताः.
तथा स्तरणमुख्येषु संविष्टाश्चापरा स्त्रियः तथा स्तरणमुख्येषु संविष्टाश्चापराश्रियः स्त्रियः मूरजेषु मृदङ्गेषु चिलिकासु चेलिकासु च मूरजेषु मृदङ्गेषु चेलिकासु च संस्थिताः तथा स्तरणमुख्येषु संविष्टाश्चापराश्रियः स्त्रियः स्त्रियः Sri you are saying, right? You are not saying Sri. स्त्रियः Correct. मुरजेषु मृदङ्गेषु चेलिकासु च संस्थिताः तथा स्तरणमुख्येषु संविष्टाश्चापरा स्त्रियः अङ्गनानां सहस्रेण भूषितेन विभूषणैः अङ्गनानां सहस्रेण भूषितेन विभूषणैः रूपसल्लापशीलेन युक्तगीतार्थभाषिणा रूपसल्लापशीलेन युक्तगीतार्थभाषिणा अङ्गनानां सहस्रेण भूषितेन विभूषणैः रूपसल्लापशीलेन गीतार्थभाषिणा Excellent. अङ्गनानां सहस्रेण भूषितेन विभूषणैः रूपसल्लापशीलेन युक्तगीतार्थभाषिणा देशकालाभियुक्तेन युक्तवाक्याभिधायिना देशकालाभियुक्तेन युक्तवाक्याभिधायिना रक्ताधिकेन संयुक्तान् ददर्श हरियूथपः रताधिकेन संयुक्तान् ददर्श हरियूथपः देशकालाभियुक्तेन युक्तवाक्याभिधायिना रताधिकेन संयुक्तान् ददर्श हरियूथपः देशकालाभियुक्तेन युक्तवाक्याभिधायिना रताधिकेन संयुक्तान् ददर्श हरियूथपः अन्यत्रापि वरस्त्रीणां रूपसल्लापशायिना अन्यत्रापि वरस्त्रीणां रूपसल्लापशायिनाम् Anya, you give us stress. Anyatrapi nyatra should happen dvitva over there. Instead of saying plain anyatra, अन्यत्रापि अन्यत्रापि वरस्त्रीणां रूपसल्लापशायिनाम् सहस्रं युवतीनां तु प्रसुप्तं sorry सहस्रं युवतीनां तु प्रसुप्तं सददर्शः सहस्रं युवतीनां तु प्रसुप्त तु will be dvitva प्रसुप्तं सददर्शः again सहस्रं युवतीनां तु प्रसुप्तं सददर्शः Anuswaras yakara you are doing Anuswaras yakara Sahasrai Yuvatinam Prasuptam अन्यत्रापि वरस्त्रीणां रूपसल्लापशायिनां सहस्रं युवतीनां तु प्रसुप्तं सददर्शः Prasuptam Yuvatinam Prasuptam Tu is a dvitva सहस्रं युवतीनां that's what Anuswara Nyakara because here is there Sahasrai Yuvatina
सहस्रं युवतीनां तु प्रसुप्तां स ददर्शः Correct. अन्यत्रापि वरस्त्रीणां रूपसल्लापशायिनां सहस्रं युवतीनां तु प्रसुप्तं स ददर्शः देशकालाभियुक्तं तु युक्तवाक्याभिधायि देशकालाभियुक्तां तु युक्तवाक्याभिधायि तत् रताविरतसंसुप्तं ददर्श हरियूथपः रताविरतसंसुप्तं ददर्श हरियूथपः देशकालाभियुक्तां तु युक्तवाक्याभिधायि तत् रताविरतसंसुप्तं ददर्श हरियूथपः Very good. देशकालाभियुक्तं तु देशकालाभियुक्तं तु युक्तवाक्याभिधायि तत् रताविरतसंसुप्तं ददर्श हरियूथपः तासां मध्ये महाबाहुः शुशुभे राक्षसेश्वरः तसां मध्ये not tasa tasa किमत्र तासां मध्ये महाबाहुः शुशुभे राक्षसेश्वरः तेश्वरः गोष्ठे महति मुख्यानां गवां मध्ये यथा वृषः गोष्ठे महति मुख्यानां गवां मध्ये यथा वृषः तासां मध्ये महाबाहुः शुशुभे राक्षसेश्वरः गोष्ठे महति मुख्यानां गवां मध्ये यथा वृषः. Excellent, well done. And I like your presence of mind that how you go back and correct realizing your own things. Very nice, very conscious. Thank you, auntie. तासां मध्ये महाबाहुः शुशुभे राक्षसेश्वरः गोष्ठे महति मुख्यानां गवां मध्ये यथा वृषः. Indiraji, you do about 4 verses for you to try. स राक्षसेन्द्र शुशुभे ताभिः परिवृतः स्वयम्. You are on mute, Indraji. You are on mute, Indraji. You are not able to unmute? Padmaji, you will do 4 verses. स राक्षसेन्द्र शुशुभे ताभिः परिवृतः स्वयम्. स राक्षसेन्द्र शुशुभे ताभिः परिवृतः स्वयम्. करेणुभिर्यथारण्ये परिकीर्णो महाद्विपः. करेणुभिर्यथारण्ये परिकीर्णो महाद्विपः. स राक्षसेन्द्र शुशुभे ताभिः परिवृतः स्वयं करेणुभिर्यथारण्ये परिकीर्णो महाद्विपः. स राक्षसेन्द्र शुशुभे ताभिः परिवृतः स्वयं करेणुभिर्यथारण्ये परिकीर्णो महाद्विपः. सर्वकामैरुपेतां च पानभूमिं महात्मनः. सर्वकामैरुपेतां च पानभूमिं महात्मनः. तदर्श कपिशार्दूलस्तस्य रक्षः पतेर्गृहे. ददर्श कपिशार्दूलस्तस्य रक्षः पतेर्गृहे.
सर्वकामैरुपेताञ्च बाणभूमिं महात्मनः ददर्श कपिशार्दूलस्तस्य रक्षः पतेर्गृहे सर्वकामैरुपेताञ्च पानभूमिं महात्मनः ददर्श कपिशार्दूलस्तस्य रक्षः पतेर्गृहे मृगाणां महिषाणां च वराहाणां च भागशः मृगाणां महिषाणां च वराहाणां च भागशः तत्र न्यस्तानि मांसानि पानभूमौ ददर्श सः तत्र न्यस्तानि मांसानि पानभूमौ ददर्श सः मृगाणां महिषाणां च वराहाणां च भागशः तत्र न्यस्तानि मांसानि पानभूमौ ददर्श सः मृगाणां महिषाणां च वराहाणां च भागशः तत्र न्यस्तानि मांसानि पानभूमौ ददर्श सः रौक्मेषु च विशालेषु भाजनेष्वप्यभक्षितान् रौक्मेषु च विशालेषु भाजनेष्वप्यभक्षितान् ददर्श कपिशार्दूलो मयूरान् कुक्कुटंस्तथा ददर्श कपिशार्दूलो मयूरान् कक्कुटांस्तथा कुटा कक्कुटांस्तथा कक्कु कुक्कु कुक्कुटांस्तथा ददर्श कपिशार्दूलो मयूरान् कुक्कुटांस्तथा रौक्मेषु च विशालेषु भाजनेष्वप्यभक्षितान् ददर्श कपिशार्दूलो मयूरान् कुक्कुटांस्तथा रत्नाजी रौक्मेषु च विशालेषु भाजनेष्वप्यभक्षितान् ददर्श कपिशार्दूलो मयूरान् कुक्कुटांस्तथा Indraji, your mic you can unmute now. No? No, it's okay. Correct. So then we can pause over here, and next week we don't have a session. It's the eve of Onam. Tiruvonam is on 26th, so we don't have a session next week. But the following week we'll continue from the 16th verse of 11th chapter. So we pause over here. In the meanwhile, please do read the meanings and come of the previous chapter, what we have finished, and the verses which we have finished, or even just read the chapter so that the chanting becomes easier. We can realize what story is going on from the words that are coming. So please do read. We'll pause for today. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ओम श्रीगुरुभ्यो नमः हरिः ओम श्री सीतारामचन्द्रार्पणमस्तु. Hari Om everyone. Thank you for joining. Happy Onam in advance. See you the following week. Hari Om. Thank you, Shaji. Thank you, Ashaji. Hari Om Varshaji. Hari Om, my dear darling. Stay. Hari Om, thank you. Hari Om. Thank you.